सुतां तदीयां सुरभेः सुधां ददीयां सुरभेः सुधां ददीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः कृत्वा प्रतिनिधिं शुचिः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः आराधय सपत्नीकः आराधय सपत्नीकः प्रीता कामदुघा हि सा प्रीता कामदुग्राहिसा प्रीता कामदुग्राहिसा सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा हि सा सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामधुगा हि सा तर्हि का गतिः इत्यतः इदानीं कुर्मः दिलीपस्तु वसिष्ठस्य शरणं गतः इदानीं पुत्रप्राप्त्यर्थम् उपायः वसिष्ठेन कर्तव्यः यथा कथमपि कर्तव्यः इति कृत्वा वसिष्ठः वदति सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा हि सा आराधय वर्तते विद्यते भवति इति वा अध्याहारः इति क्रियापदद्वयमस्ति आराधय इति क्रियापदं पूर्वं स्वीकुर्मः आराधय काम आराधय तदीयां सुताम् आराधय तदीयां नाम कामधेन्वाः सुरभेः सुतां नन्दिनी नाम्नीं सुताम् आराधय किं कृत्वा आराधय प्रतिनिधिं कृत्वा आराधय तस्याः प्रतिनिधिं कृत्वा सुरभेः प्रतिनिधिं कृत्वा इदानीं तु सुरभिः कामधेनुः दुर्लभा दुष्प्राप्य तत्र गन्तुमपि पातालं गन्तुमपि न शक्नुमः सापि इदानीं न प्रतिनिवर्तते इति कृत्वा तस्याः सुरभेः प्रतिनिधिं कृत्वा तदीयां सुतामेव प्रतिनिधिं कृत्वा त्वम् आराधय कीदृशस्वम् आराधय शुचिः सपत्नीकः आराधय शुचिः भूत्वा शुचिः अंतःकरणे शुद्धः इंद्रियैरपि शुद्धः नियतेन्द्रियः सन् नियतान्तःकरणः सन् समर्दमादि आचरणेन शुचिः भूत्वा सपत्नीकः व्रतानुष्ठानं कुरु इत्यर्थः व्रतम् अनुतिष्ठ तदा किं भवति इत्यः तस्य परिणामं सा प्रीता सा नन्दिनी सुरभेः सुता प्रीता कामदुघा भवति कामदुघा सर्वान् कामान् प्रापयति सर्वान् कामान् ददाति कामान् अनुगृह्णाति इत्यर्थः कामधुक् कामधुगा कामधुक् इति पुल्लिङ्गे कामदुघा इति स्त्रीलिङ्गे विवक्षायां कामदुघा सा प्रीता सा नन्दिनी सुरभेः सुता प्रीता स्यात् कामधुगा भवति सर्वान् कामान् प्रददाति इत्यर्थः तस्याः सुरभेः इयं तदीया तां सुतां सुरभेः प्रतिनिधिं कृत्वा शुचिः शुद्धः सह पत्न्या वर्तते इति सपत्नीकः सन् नदीऋतश्च इति कप्रत्ययः नदी संज्ञा येषां शब्दानां ऋतश्च ऋकारान्तशब्दानां च समासान्ते कप्रत्ययः भवति इत्यर्थः यस्य पत्न्या सह वर्तते इति सहस्य स आदेशः इति स पत्नी कप्रत्ययः सपत्नीकः सभर्तृकः प्रोषितभर्तृका इत्यादि प्रयोगाः दृश्यन्ते इति कप्रत्ययः आराधय हि यस्मात् कारणात् सा प्रीता तुष्टा सती कामान् दोग्धि इति कामदुघा भवति दुहः कब्घश्च
इति कप् प्रत्ययः घादेशश्च सत्वमेकान्तरां तस्या मदीयां वत्समातरम् आराधय सपत्नीकः सा वां कामं प्रदास्यति। अत्र श्लोके एव भेदः अस्ति, परन्तु समानार्थः सः त्वम् एतादृशः त्वं यस्य ईप्सितं सन्तानप्राप्तिः एकान्तरां तस्याः एकान्तराम् अन्यां मदीयां वत्समातरं मदीयां मम सकाशे वर्तमानाम् इत्यर्थः। वसिष्ठस्य आश्रमे तिष्ठति सा का सुरभेः सुता कामधेन्वाः सुता सा वत्समाता अस्ति। सा सवत्सा सा अस्ति। तस्याः अपि नन्दिन्याः अपि वत्सः अस्ति इति कृत्वा सा वत्सला वत्समातरं मदीयां वत्समातरम् एकान्तरां त्वम् आराधय सपत्नीकः भूत्वा आराधय। सा नन्दिनी वां युवयोः वां नाम युवयोः कामं प्रदास्यति इष्टम् ईप्सितं प्रदास्यति। सत्वं शप्तः सुरभेः एकया सन्तत्या व्यवधानं यस्याः तां तद्दौहित्रीं मद्गृहस्थां धेनुं सभार्यः प्रसादय वत्सजननीम् इत्यक्रूरत्वं तस्याः। वत्सजननी वत्समाता इति अत्र पदप्रयोगेण तस्याः नन्दिन्याः अक्रूरत्वं कृपाविष्टत्वम् इत्यर्थः तस्याः उक्तं। तद्दौहित्री युवयोः अभिलाषं करिष्यति इति। सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा हि सा।